श्रीनिर्मितश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताब्तोधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वम् त्वं सर्वस्वन्नो प्रभो विश्वमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते पापं तापं व्याधिमाधिं च दैन्यं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीक्ष वीशईशास्त्रजूते त्कष्टादुद्धरास्मा नमस्ते नान्यस्राता नापिदाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते होरात्कष्टा दुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरा कष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवेत् हे ेपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टादुत्तरास्मा नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सकुरुस्त्वम् त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीक्ष ईशास्य जूते ोरात्कष्टादुधरास्मा नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते होरात् कष्टा दुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवेत् े पादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टादुदरास्मा नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वम् सर्वस्वन्नो प्रभो विश्वमूर्ते घोराकष्टा तुद्धरास्मा नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीष जूते। त्कष्टा दुर्धरास्मा नमस्ते नान्यस्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते होरात् कष्टा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवे पादश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् देवा। पाहि देवादिदेव भावग्राह्य क्लेशहारिं सुकीर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वम् ं सर्वस्वन्नो प्रभो विश्वमूर्ते घोराकष्टा नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीक्ष ईशास्य जूते ोरात्कष्टादुद्धरास्मा नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते होरात्कष्टा दुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोराकष्टा दुग्धरास्मा नमस्ते श्लोकपञ्चकमेतज्जो लोकमङ्गलवर्धनं प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवेत् इति सरस्वती विरचितम् श्री दत्तात्रेय प्रार्थनास्तोत्रम्पूर्णम् या सङ्गतिने स विरागजाला मनोदरीता जडभासगेला साक्षाद परात्मा मजभेत वेला मिसरू कसामी गुरुपा दुखाला